पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति जयत्पुजित्वानि धूपं दीपं दर्शयामि भक्त्या दीपं प्रयच्छामि देवायो परमात्मने त्राहि मां निर्यात् घोरा दीपज्योतिर्नमोऽस्तुते धूपं दीपं दर्शयामि हस्तप्रक्षालनम् पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति जयत्पुजित्वानि धूपं दीपं दर्शयामि भक्त्या दीपं प्रयच्छामि देवायो परमात्मने त्राहि मां निर्यात् घोरा दीपज्योतिर्नमोऽस्तुते धूपं दीपं दर्शयामि हस्तप्रक्षालनम् पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति जयत्पुजित्वानि धूपं दीपं दर्शयामि भक्त्या दीपं प्रयच्छामि देवायो परमात्मने त्राहि मां निर्यात् घोरा दीपज्योतिर्नमोऽस्तुते धूपं दीपं दर्शयामि हस्तप्रक्षालनम्